ॐ नमो भगवते वासुदेवाय। श्रीगजेन्द्रमोक्षम्। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचित्तिरोहितम् अविद्यदृक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः। न यस्य देवार्ष्यः पदं विदुः जन्तु पुनः कोर्हति गन्तुमीरितुं। यथा नकस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणाश्रमावतु। दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्ति लोकव्रतमव्रणं वने भूतात्मभूता सुहृदा समे गतिः। न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा। तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय नमो ज्ञानघनाय च। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाय योक्ताय सदा भासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमन् मायेयमहार्णवाय। नमोपवर्गाय परायणाय गुणार्णिच्छन्न चिदुष्मपाय। तच्छोविस्फूर्जितमानसाय नैष्कर्म भावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। माद्रक्प्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय। श्वासेन सर्वतनुब्रह्मणसि प्रतीत प्रत्यग्रसे भगवते वृहते नमस्ते। आत्मात्मजाप्तग्रहवित्तजनेषु शक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभीषहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थ विमुक्तिकामा भजन्ते इष्टां गतिमाप्नुवन्ति। किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे हृदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थः वाञ्छन्ति वै भगवत्प्रपन्नाः। अत्यद्भुतं तच्चरितं सुमङ्गलं
गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीढे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपभेदेन हलव्या च कलया कृताः यथार्चिसोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः कानि शरीरसर्गाः स वै न देवासुरमर्त्य तिर्यङ्ग न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाख्यम् अन्तर्बहिश्चावतयेव योन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगिरन्यतकर्माणि हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो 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 नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणां मनवाप्यवर्त्मने नायं वेद समात्मानं यच्चक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमाना नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलां रमयो हरिराविरासीत् तं तद्वदात्मुपलभ्य जगन्निवास स्तोत्रं निशम्य दिविजैः संस्तु वद्भिः छन्दोमयेन गरुणेन समूह्यमानः चक्रायुधोऽव्यगमदासु यतो गजेन्द्रः सौन्तसरेश्वरबलेन गृहीतयातो दृष्ट्वा गरुत्मतिहरिं उपातचक्रम् उत्क्षिप्य साम्बुजकरं गिरिमः कृष्णान् नारायणाखिलगुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमास सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचितुस्त्रियाणाम् श्रीनारायणार्पणमस्तु। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वच तत्तिरोहितम् अविद्यदृक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेभिर्विराजते विभुः न यस्य देवार्ष्यः पदं विदुः जन्तु पुनः कोर्हति गन्तुमीरितुं
यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणाश्रमावतु दिद्रक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्ति लोकव्रतमव्रणं वने भूतात्मभूता सुहृदा समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्यय संभवाय यः क्षमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताच्छाययोक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमन्माय महार्णवाय नमोपवर्गाय परायणाय गुणार्णिच्छन्न चिदुष्मपाय तच्छोविस्फूर्जितमानसाय नैष्कर्म्य भावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रक्प्रपन्ना पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय श्वासेन सर्वतनुब्रह्मणसि प्रतीत प्रत्यग्रसे भगवते वृहते नमस्ते आत्मात्मजाप्तग्रहवित्तजनेश शक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभीषहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थ विमुक्तिकामा भजन्ते इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे हृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीढे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपभेदेन हलव्या च कलया कृताः यथार्चिसोऽग्ने सवितुर्गवस्तयो निर्यान्ति संयान्ति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः कानि शरीरसर्गाः स वै न देवासुरमर्त्य तिर्यङ्ग न स्त्री न षण्डो न पुमानजन्तुः नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामो मुयाक्यम् अन्तर्बहिश्चावत एव योन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं
विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं। योगिरन्यतकर्माणि हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम्। नमो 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 नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलदिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणां मनवाप्यवर्त्मने। नायं वेद स्वमात्मानं यच्चक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकदेव उवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमाना नैते यदोपसस्रपुर्निखिलात्मकत्वात् तत्राखिलां रमयो हरिराविरासीत् तं तद्वदात्मुपलभ्य जगन्निवास स्तोत्रं निशम्य दिविजैः संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमानः चक्रायुधोऽभ्यगमदासु यतो गजेन्द्रः सौन्तसरेश्वरबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं उपातचक्रम् उत्क्षिप्य साम्बुजकरं गिरिमः कृच्छ्रान्। नारायणाखिलगुरो भगवन् नमस्ते तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार। ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचितुस्त्रियाणाम्। श्रीनारायणार्पणमस्तु। श्रीशुक उवाच एवं विवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वच तत्तिरोहितम् अविद्यदृक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीत् गहनं गभीरं यस्तस्य पारेभिर्विराजते विभु न यस्य देवार्ष्यः पदं विदुः जन्तु पुनः कोर्हति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणा समावतु। दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्ति लोकव्रतमभृणं वने भूतात्मभूता सुहृदा समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च
क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे अष्टाक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमनाय महार्णवाय नमोपवर्गाय परायणाय गुणार्णिच्छन्न चिदुष्मपाय तच्छोविस्फूर्जितमानसाय नैष्कर्म भावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। माद्रक्पन्ना पशुपास्मि मोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय श्वासेन सर्वतनुब्रह्मणसि प्रतीत प्रत्यग्रसे भगवते वृहते नमस्ते। आत्मात्मजाप्तग्रहवित्तजनेषु शक्ते दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभीषहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थ विमुक्तिकामा भजन्ते इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे हृदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थः वाञ्छन्ति वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीढे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपभेदेन हलव्या च कलया कृताः। यथार्चिसोऽग्ने सवितुर्गवस्तयोर्निर्यान्ति संयान्ति सकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः कानि शरीरसर्गाः स वै न देवासुरमर्त्य तिर्यङ्ग न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाक्यम् अन्तर्बहिश्चावतयेव योन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगिरन्यतकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगे संतं नतोऽस्म्यहम्। नमो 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 नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलद्विगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणां मनवाप्यवर्त्मने। नायं वेद समात्मानं यच्चक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकदेव उवाच एवं गजेन्द्रमुपवर्णित निर्विशेषं ब्रह्मादयो विविधलिङ्गविदाभिमाना नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलां रमयो हरिराविरासीत् तं तद्वदात्मुपलभ्य जगन्निवास। स्तोत्रं निशम्य दिविजैः संस्तुवद्भिः छन्दोमयेन गरुणेन समूह्यमानः चक्रायुधो व्यगमदासु यतो गजेन्द्रः सौन्तसरेश्वरबलेन गृहीतयार्तो
दृष्ट्वा गरुत्मतिहरं उपातचक्रम् उत्क्षिप्य साम्बुजकरं गिरिमः कृच्छ्रान् नारायणाखिलगुरो भगवन् नमस्ते। तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमास सरसा कृपयोज्जहार। ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुचितुस्त्रियाणाम्। श्रीनारायणार्पणमस्तु।